नमः। अथो त्रयोदशोऽध्यायः। स्केत्रोगो विभागो योगः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रो मित्रो विधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञो इति तद्विदः। क्षेत्रज्ञाञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यत्प्रभावस्य तत्समासेनु मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विनिश्चितैः मोहाभूतानहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा देश सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वम् अदम्भितम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचम् संयमात्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अनहङ्कारो एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् अशक्तिरनभिसङ्गो पुत्रदारो गृहादिषु नित्यं च समचित्तम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तो देशसेवितम् अरतिचरणसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत् परं ब्रह्म न सत्तन्नासज्जते सर्वतोपानिपादं तत् सर्वतोऽस्तिशिरोमुखं सर्वतो श्रुतिमल्लोके सर्वमावृत्य सर्वेन्द्रियो गुणाभासम् सर्वेन्द्रियो विवर्जितम् असक्तं सर्वभृच्चैव निर्गुणो गुणभोक्तृ च बहिरन्तश्च भूतानाम् आचारं चारमेव च शुष्कता तदभिज्ञानं दूरस्थं चान्तिके च तम् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतो भृत्यो तदज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमस परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विस्थितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तो एतद्विज्ञाय मद्भावोपपद्यते प्रकृतिं पुरुषं चैव विद्वानादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष सुखदुःखानां भुङ्क्ते हेतुर्नुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारोणान् गुणसङ्गस्य सदा सज्जनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परो नाप्नोति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृति च गुणैः सह
सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते तात्मि पश्यन्ति केचिदात्मानमात्मनाम् अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये ते वामजानन्तो श्रुत्वा भाषते तेऽपि चाति तरन्तेव मृत्युश्रुतिं परायणाः यावत् सञ्जायते किञ्चित् सत्यं स्थावरजङ्गमम् क्षेत्रसंयोगसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनाशस्य विनाशन्तं यो पश्यति स पश्यति समं पश्यन् हि सर्वत्र समोपस्थितमीश्वरं न हि नस्तात्मनात्मानं ततो जाति परं गतिं प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः य पश्यति तदात्मानम् अकर्तां स न पश्यति यदा भूत पृथग्भावम् एकस्थानं पश्यति ततो एव च विस्तारं ब्रह्म सम्पदे तदा अनादितार्निगुणतात् परमात्मानमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयतेकः कृष्णं लोकमिमं रविः क्षेत्रौ क्षेत्रौ तथा कृष्णं प्रकाशयति भारतः क्षेत्रौ क्षेत्रौ द्वयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृतिमोक्षं च ते विदुर्जान्ति ते परम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्र विभागयोगो नाम त्रयोदशोऽध्यायः। हरि ओम तत्सत्। हरि ओम तत्सत्। हरि ओम तत्सत्।